श्री आदित्यस्तोत्रम् नवग्रहाणां सर्वेषां सूर्यादीना पृथक् पृथक् पीडा च दुस्सहा राजन् जायेते सततं नृणां पीडानाशय राजेन्द्र नमामि शृणु भास्वतः सूर्यदीनां च सर्वेषा पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पुरुषाकः शीघ्रको रवि भगस्तुवष्टा अर्यर्मा हंसो हेलिस्तेजो निधि हरि दीननाथो दिनकरः सप्तसप्ति प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहन हरिदक्षः कालवक्त्रः कर्मसाक्षी जगत्पति पदीनी बोधको भानु भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्ष कालात्मा कश्यपात्मजः नवग्रहाणां सर्वेषां सूर्यादीना पृथक् पृथक् पीडा च दुस्सहा राजन् जायेते सततं नृणां पीडानाशय राजेन्द्र नमामि शृणु भास्वतः सूर्यदीनां च सर्वेषा पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पुरुषाकः शीघ्रको रवि भगस्तुवष्टा अर्यर्मा हंसो हेलिस्तेजो निधि हरि दीननाथो दिनकरः सप्तसप्ति प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहन हरिदक्षः कालवक्त्रः कर्मसाक्षी जगत्पति पदीनी बोधको भानु भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्ष कालात्मा कश्यपात्मजः नवग्रहाणां सर्वेषां सूर्यादीना पृथक् पृथक् पीडा च दुस्सहा राजन् जायेते सततं नृणां पीडानाशय राजेन्द्र नमामि शृणु भास्वतः सूर्यदीनां च सर्वेषा पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पुरुषाकः शीघ्रको रवि भगस्तुवष्टा अर्यर्मा हंसो हेलिस्तेजो निधि हरि दीननाथो दिनकरः सप्तसप्ति प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहन हरिदक्षः कालवक्त्रः कर्मसाक्षी जगत्पति पदीनी बोधको भानु भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्ष कालात्मा कश्यपात्मजः नवग्रहाणां सर्वेषां सूर्यादीना पृथक् पृथक् पीडा च दुस्सहा राजन् जायेते सततं नृणां पीडानाशय राजेन्द्र नमामि शृणु भास्वतः सूर्यदीनां च सर्वेषा पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पुरुषाकः शीघ्रको रवि भगस्तुवष्टा अर्यर्मा हंसो हेलिस्तेजो निधि हरि दीननाथो दिनकरः सप्तसप्ति प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहन हरिदक्षः कालवक्त्रः कर्मसाक्षी जगत्पति पदीनी बोधको भानु भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्ष कालात्मा कश्यपात्मजः नवग्रहाणां सर्वेषां सूर्यादीना पृथक् पृथक् पीडा च दुस्सहा राजन् जायेते सततं नृणां पीडानाशय राजेन्द्र नमामि शृणु भास्वतः सूर्यदीनां च सर्वेषा
पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पुरुषाकः शीघ्रको रवि भगस्तुवष्टा अर्यर्मा हंसो हेलिस्तेजो निधि हरि दीननाथो दिनकरः सप्तसप्ति प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहन हरिदक्षः कालवक्त्रः कर्मसाक्षी जगत्पति पदीनी बोधको भानु भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्ष कालात्मा कश्यपात्मजः स्नौग्रहाणां सर्वेषां सूर्यादीना पृथक् पृथक् पीडा च दुस्सहा राजन् जायेते सततं नृणां पीडानाशय राजेन्द्र नमामि शृणु भास्वतः सूर्यदीनां च सर्वेषा पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पुरुषाकः शीघ्रको रवि भगस्तुवष्टा अर्यर्मा हंसो हेलिस्तेजो निधि हरि दीननाथो दिनकरः सप्तसप्ति प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहन हरिदक्षः कालवक्त्रः कर्मसाक्षी जगत्पति पदीनी बोधको भानु भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्ष कालात्मा कश्यपात्मजः स्नौग्रहाणां सर्वेषां सूर्यादीना पृथक् पृथक् पीडा च दुस्सहा राजन् जायेते सततं नृणां पीडानाशय राजेन्द्र नमामि शृणु भास्वतः सूर्यदीनां च सर्वेषा पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पुरुषाकः शीघ्रको रवि भगस्तुवष्टा अर्यर्मा हंसो हेलिस्तेजो निधि हरि दीननाथो दिनकरः सप्तसप्ति प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहन हरिदक्षः कालवक्त्रः कर्मसाक्षी जगत्पति पदीनी बोधको भानु भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्ष कालात्मा कश्यपात्मजः स्नौग्रहाणां सर्वेषां सूर्यादीना पृथक् पृथक् पीडा च दुस्सहा राजन् जायेते सततं नृणां पीडानाशय राजेन्द्र नमामि शृणु भास्वतः सूर्यदीनां च सर्वेषा पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पुरुषाकः शीघ्रको रवि भगस्तुवष्टा अर्यर्मा हंसो हेलिस्तेजो निधि हरि दीननाथो दिनकरः सप्तसप्ति प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहन हरिदक्षः कालवक्त्रः कर्मसाक्षी जगत्पति पदीनी बोधको भानु भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्ष कालात्मा कश्यपात्मजः स्नौग्रहाणां सर्वेषां सूर्यादीना पृथक् पृथक् पीडा च दुस्सहा राजन् जायेते सततं नृणां पीडानाशय राजेन्द्र नमामि शृणु भास्वतः सूर्यदीनां च सर्वेषा पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पुरुषाकः शीघ्रको रवि भगस्तुवष्टा अर्यर्मा हंसो हेलिस्तेजो निधि हरि दीननाथो दिनकरः सप्तसप्ति प्रभाकरः विभावसु वेदकर्ता
वेदांगो वेदवाहन हरिदक्षः कालवक्त्रः कर्मसाक्षी जगत्पति पदीनिबोधको भानु भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्ष कालात्मा कश्यपात्मजः नवग्रहाणां सर्वेषां सूर्यादीना पृथक् पृथक् पीडा च दुस्सहा राजन् जायेते सततं नृणां पीडानाशय राजेन्द्र नमामि शृणुभास्वतः सूर्यदीनां च सर्वेषा पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पुरुषाकः शीघ्रको रवि भगस्तुवष्टा अर्यर्मा हंसो हेलिस्तेजो निधि हरि दीननाथो दिनकरः सप्तसप्ति प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहन हरिदक्षः कालवक्त्रः कर्मसाक्षी जगत्पति पदीनिबोधको भानु भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्ष कालात्मा कश्यपात्मजः नवग्रहाणां सर्वेषां सूर्यादीना पृथक् पृथक् पीडा च दुस्सहा राजन् जायेते सततं नृणां पीडानाशय राजेन्द्र नमामि शृणुभास्वतः सूर्यदीनां च सर्वेषा पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पुरुषाकः शीघ्रको रवि भगस्तुवष्टा अर्यर्मा हंसो हेलिस्तेजो निधि हरि दीननाथो दिनकरः सप्तसप्ति प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहन हरिदक्षः कालवक्त्रः कर्मसाक्षी जगत्पति पदीनिबोधको भानु भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्ष कालात्मा कश्यपात्मजः नवग्रहाणां सर्वेषां सूर्यादीना पृथक् पृथक् पीडा च दुस्सहा राजन् जायेते सततं नृणां पीडानाशय राजेन्द्र नमामि शृणुभास्वतः सूर्यदीनां च सर्वेषा पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पुरुषाकः शीघ्रको रवि भगस्तुवष्टा अर्यर्मा हंसो हेलिस्तेजो निधि हरि दीननाथो दिनकरः सप्तसप्ति प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहन हरिदक्षः कालवक्त्रः कर्मसाक्षी जगत्पति पदीनिबोधको भानु भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्ष कालात्मा कश्यपात्मजः नवग्रहाणां सर्वेषां सूर्यादीना पृथक् पृथक् पीडा च दुस्सहा राजन् जायेते सततं नृणां पीडानाशय राजेन्द्र नमामि शृणुभास्वतः सूर्यदीनां च सर्वेषा पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पुरुषाकः शीघ्रको रवि भगस्तुवष्टा अर्यर्मा हंसो हेलिस्तेजो निधि हरि दीननाथो दिनकरः सप्तसप्ति प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहन हरिदक्षः कालवक्त्रः कर्मसाक्षी जगत्पति पदीनिबोधको भानु भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्ष
कालात्मा कश्यपात्मजः नवग्रहाणां सर्वेषां सूर्यादीना पृथक् पृथक् पीडा च दुस्सहा राजन् जायेते सततं नृणां पीडानाशय राजेन्द्र नमामि शृणु भास्वतः सूर्यदीनां च सर्वेषा पीडा नश्यति शृण्वतः आदित्यः सविता सूर्यः पुरुषाकः शीघ्रको रवि भगस्तुवष्टा अर्यर्मा हंसो हेलिस्तेजो निधि हरि दीननाथो दिनकरः सप्तसप्ति प्रभाकरः विभावसु वेदकर्ता वेदांगो वेदवाहन हरिदक्षः कालवक्त्रः कर्मसाक्षी जगत्पति पदीनी बोधको भानु भास्करः करुणाकरः द्वादशात्मा विश्वकर्मा लोहितांगस्तमोनुदः जगन्नाथो रविन्दाक्ष कालात्मा कश्यपात्मजः श्री आदित्यहृदयस्तोत्रम् सम्पूर्णम्।